व्यक्तियोजकत्वमेव नायकत्वलक्षणं धर्मसेवकत्वमेव शास्त्रतत्त्वचिन्तनम् स्नेह शक्तिशील शौर्य देशभक्ति भूषितं साधयेम शीघ्रमेव कार्यकर्तृमण्डलम्। नमस्कारः। शीघ्रमेव साधितं विश्वस्य बृहत्तमं कोरोना संक्रमण प्रतिरोधी सूच्यौषधाभियानं साम्प्रतं साधयामः वैश्विकीम् इमां वार्तावली। इयं ऋचा स्वागतं व्याहरति भवद्भ्यः प्रिय दर्शकेभ्यः। अयमहं मुकुलोऽपि अभिनन्दामि सर्वान्। वार्तावल्याः विशिष्टाङ्के सूच्यौषधपरम् अभियानं त्रिज्यातिथेः वैदुष्यपूर्णः साक्षात्कारः गीतानुवादस्पर्धा परिणामश्च अद्य विशिष्टतां भजन्ते। मुकुल, कोरोना संक्रमणं पराजयमुखं प्रापयितुम् आत्मनियन्त्रणपरं ज्ञानम् अतीव आवश्यकम्। सत्यं कथयति भवती। ज्ञानं समेषां गुणानाम् आभरणमिव। प्रिय प्रेक्षकाः, पश्यामः गुणख्यापकं ज्ञानवर्धकं सुभाषितम्। अष्टौ गुणाः पुरुषं दीपयन्ति प्रज्ञा च कौल्यं च दमः श्रुतं च पराक्रमश्च बहुभाषिता च दानं यथाशक्ति कृतज्ञता च। आठ गुण पुरुष को सुशोभित करते हैं। बुद्धि, सुंदर चरित्र, आत्मनियंत्रण, शास्त्र अध्ययन, साहस, मितभाषिता, यथाशक्ति दान और कृतज्ञता। 8 qualities adorn a man: intellect, good character, self-control, study of scriptures, valor, less talking, charity as per capability, and gratitude. प्रिय दर्शकाः, यथा एते अष्टगुणाः मानवेषु सुशोभन्ते तथैव वार्तावल्यां प्रवाही वार्ताः सुशोभन्ते। चलामस्तावत् प्रवाही वार्ताक्रमं प्रति। प्रधानमंत्री नरेंद्र मोदी विश्वस्य बृहत्तम टीकाकरण अभियानस्य आरम्भं व्यदधात्। प्रधानमन्त्रिणा कथितं यत् कोरोना रोगं विरुध्य भारतसङ्घर्षः आत्मविश्वास आत्मनिर्भरतयोरवर्तत। देशेन अस्मिन् सङ्घर्षे विजयविश्वासः लक्ष्यगतोऽभवत्। अयोध्यायां विरच्यमान श्रीराममन्दिराय निधिसमर्पणाभियानारम्भो अभवत्। तत्सदस्याः राष्ट्रपति रामनाथ कोविन्देन देहल्याम् अमिलन्। राष्ट्रपतिः सर्वादौ 105 लाख रूप्यकात्मक निधिम् अर्पयत्। सेना दिवसावसरे रक्षा प्रमुख विपिन रावत सहितं त्रिसैन्यप्रमुखा अपि नेशनल वॉर मेमोरियल इत्यत्र वीरयोद्धृभ्यः श्रद्धाञ्जलिम् आयच्छन्। थलसेनाध्यक्ष MM नरवणे उक्तवान् यत् गलवान् वीरबलिदानं व्यर्थं नैव भविता। सर्वकारः 83 स्वदेशी युद्धविमानानां तेजस इत्यभिधां क्रयाय स्वीकृतिम् अदात्। 48 सहस्रकोटि रूप्यकावच्छिन्न रक्षाक्षेत्रे आत्मनिर्भर भारताभियानं सवेगम् अग्रगामी भविता। 51तम भारतान्तराष्ट्रिय चलचित्र महोत्सव आरम्भो अभवत्। गोवायाम् इफ्फी महोत्सवे सामुख्यं प्रामुख्यं च भविता बांग्लादेशदेशः। समारोहे प्रसिद्ध चलचित्राणां चारुलता, पाथेर पांचाली, घरो बाइरे, शतरंज के खिलाड़ी, सोनार केल्ला इत्येषां प्रदर्शनं भविता। देशे सहर्षोल्लासं प्रकृति परिवर्तन सम्बद्ध पर्व मकर संक्रांतिरपर पर्यायं पोंगल बिहु इत्येतत् आमानितं। देशवासिनः पुनीतसरित्सु विशेषतो स्नानं विहितवन्तः। अमेरिकायाः नवनिर्वाचित राष्ट्रपतिः जो बाइडेन जनवरी मासस्य 20 दिनाङ्के शपथं गृहीता। समारोहे कामपि राजनीतिक हिंसाशङ्कां सन्ध्यायन् वाशिंग्टन नगरे सुरक्षाव्यवस्था सुदृढीकृता। राजधानी हिंसा प्रकरणे अमेरिक प्रतिनिधिसभा डोनाल्ड ट्रम्प इत्यस्य महाभियोगपक्षे मतदानम् अकरोत्। महाभियोगपक्षे 10 रिपब्लिकन दलीय सांसदाः मतदानम् अकुर्वन्। ट्रम्प अमेरिक इतिहासे द्वितीयवारं महाभियोगप्रस्तावभाक् आदिम राष्ट्रपतिरवर्तत। प्रिय दर्शकाः, अचिरमेव संक्रांतिः, पोंगल, माघी, उत्तरायण, उत्तरायणी इत्यभिधानरूपं मकर संक्रांति पर्व अशेष राष्ट्रे आमानितम्। ऋचे मकर संक्रांति पर्व एव अशेषे हि देशे राष्ट्रव्यापी परं सूच्यौषध प्रयोगाभियान पर्व अस्ति समारब्धम्। सत्यम्। अस्मदीय प्रशासनमपि सर्वत्र सूच्यौषधं, सर्वेभ्यः सूच्यौषधम्
इति स्वीय वचनानुपालनं विदधाति। कथन नहीं, मानो ही महतां धनम। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः। विश्वस्मिन् विश्वे सर्वतो बृहत् कोरोनारोधिसूच्यौषधप्रयोगाभियानं प्रधानमन्त्रिणा नरेन्द्रमोदिना भारतेस्ते समारब्धम्। अत्रावसरे प्रधानमन्त्रिणा देशस्य वैज्ञानिकाः, चिकित्साक्षेत्रीयाश्च जनाः समभिनन्दिताः। देशवासियों को किसी भी तरह के प्रोपेगेंडा, अफवाहें, दुष्प्रचार से बचकर रहना है। भारत के वैज्ञानिकों को और वैक्सीन से जुड़ी हमारी विशेषज्ञता पर दुनिया का ये विश्वास मेड इन इंडिया कोरोना वैक्सीन में और मजबूत होने वाला है। प्रथमचरणान्तर्वर्तिने कोरोनारोधिसूच्यौषधप्रयोगाय सर्वेषु राज्येषु स्थमेषु केन्द्रशासितप्रदेशेषु च आहत्य 3,सहस्रसङ्ख्याकानि सूच्यौषधप्रयोगकेन्द्राणि सन्ति विनिर्मितानि। प्रतिकेन्द्रं 100 लाभार्थिनः सूच्यौषधप्रयोक्तारः भवेयुः इत्यस्ति सुनिर्धारितम्। सूच्यौषधप्रयोगसम्बद्धम् एकैकमपि पदक्षेपं निभालयितुं विशिष्टस्य दूरभाषयन्त्रानुप्रयोगस्यैव वर्तते भूतं विनिर्माणं कोविन् ऐप् इति नामधेयेन। एतस्मिन् प्रथमे चरणे कोटित्रयप्रायसङ्ख्याकाः चिकित्सकीयसुरक्षाक्षेत्रीयाः समन्वितसूच्यौषधप्रयोगाः भवेयुः इत्याशास्यते। तावद् अयं कार्यक्रमविशेषः नैजप्राशासनिकक्षेत्रीयाभ्यां कोरोनासङ्क्रमणरोधतत्पराभ्याम् अग्रवर्तिकार्यकर्तृदलाभ्यां विद्यते समायोज्यमानः। जिसे कोरोना संक्रमण का रिस्क सबसे ज्यादा है, उससे पहले टीका लगेगा। जो हमारे डॉक्टर्स हैं, नर्सेस हैं, अस्पताल में सफाई कर्मी हैं, मेडिकल पैरामेडिकल स्टाफ है, वो कोरोना की वैक्सीन के सबसे पहले हकदार है। सूच्यौषधप्रयोगान्वयाय एतेषु केन्द्रेषु प्रतिजनम् अनिवार्यं स्यात् परिचयपत्र प्रदर्शनम्। समग्रतः एतत् प्रथमचरणाभियानान्तर्गतं मार्च मासान्तं यावत् कोटित्रयसङ्ख्याकजनेषु प्रतिशतं षष्टिमानाङ्कतोऽप्यधिकाः जनाः समन्वितसूच्यौषधप्रयोगाः भवेयुः। स्वास्थ्यमन्त्रालयेनास्ति ख्यापितं यत् व्याध्यन्तरग्रस्तेभ्यो जनेभ्यः कोरोनासङ्क्रमणरोधपरं सूच्यौषधं न कथमपि प्रदास्यते इति। सहैव गर्भिण्यः 12 वर्षवयोन्यूनाः बालाः अपि इमं कोरोनासङ्क्रमणरोधपरं सूच्यौषधं प्रयोक्तुं भवेयुः अक्षमाः। एतन्मध्ये विज्ञानक्षेत्रसम्बद्धैः सर्वैरपि प्रथितजनैः कोविड्-19 इत्येतत् रोधिसूच्यौषधप्रयोगपराः समग्राः अपि भ्रान्तयः सन्ति विदलिताः। वार्तावलिवृत्तं DG न्यूस्। सूच्यौषध प्रयोगाभियानमिदं मन्ये भारतभूषणत्वेन संसिद्धः। ग्रामं ग्राममुपेत्य सूच्यौषधाभियानं वर्धामहे। ऋचे ग्रामे ग्रामे आधुनिक शिक्षण प्रविधि द्वारा संस्कृत शिक्षां प्रसारयितुं संलग्नः अपरोपि कश्चन आचार्यः भारतभूषणालङ्कृतः इव भाव्यते। दक्षिणभारतस्य तमिलनाडुराज्यीयः तञ्जावूरुप्रान्तः ऐतिहासिकदृष्ट्या महत्त्वपूर्णस्थानं भजते। अस्मिन्नेव प्रान्ते जनिमलभत एकः संस्कृताचार्यः, यो हि देशस्य नैकेषु स्थलेषु संस्कृतपरम्पराम् अग्रे वर्धयन् साम्प्रतं दिल्लीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये गत 16 वर्षात् संस्कृतशिक्षकनिर्माणे योगदानं कुरुते।
तत्रत्य शिक्षासंकायाध्यक्षः आचार्यः के भारतभूषणवर्यः अस्मदीयत्रज्याप्रभागे अद्य स्वीयमतं विशदीकरोति। स्वागतं व्याहरामि भवते आचार्यवर्य। भवतामपि सुस्वागतम्। महोदय, वैदिककालाद् आरभ्य साम्प्रतं यावत् संस्कृतशिक्षणस्य के परिणामाः इति? अद्य तादृशवेदसंरक्षणं कर्णाकर्णपरम्परया यद् प्रारब्धं तद् अन्तरिक्षशिक्षापर्यन्तम् अद्य परिमितं। कथमित्युक्ते सैटेलैट् एजुकेशन् इति EduSat इति भवन्तः सर्वे जानन्ति, परिचिताः स्युः। अन्तरिक्षपर्यन्तम् इदानीं प्रचारे विद्यते। कर्णाकर्णपरम्परातः अन्तरिक्षपर्यन्तं परिवर्तितं। कालदेशवर्तमानानुगुणम् आत्मनः यः परिवर्तनं करोति सैव शिक्षा इति। अत्र पूर्वं कथञ्चित् तस्य संरक्षणम् आदौ अस्माकं लक्ष्यमस्ति ज्ञानस्य संरक्षणं, क्रमशः तस्य प्रसारः, पुनः विकासकरणम् इति। तत्र संरक्षणे कर्णाकर्णपरम्परया संरक्षितम्, अनन्तरकाले तालपत्ररूपेण तस्य संरक्षणं समागमनं वा रक्षितञ्च। राजपत्रादिकं, शिलालोकादिकं, पुनः धातुलेखाः अपि उपलभ्यन्ते। पुनः अग्रे अग्रे गुरुकुलेषु कथं लिखितवन्तः इत्युक्ते मृत्तिकासङ्ग्रहणं कृत्वा भूमौ संस्थाप्य तत्रैव लेखनकौशलस्य अभ्यासः कारितः। मुद्रणयन्त्राणां समागमनं यदा आगतं तदा ग्रन्थरूपेण अत्र परिवर्तितं। सङ्गणकद्वारा तत्रापि विशिष्टरूपेण डिजिटल् द्वारा लेखनस्य स्थाने टङ्कणमेव तावत्पर्यन्तं परिमितं। पूर्वं तु भवन्तः सर्वे जानन्ति, वैदिककालादारभ्य अद्यपर्यन्तम् अध्यापनम्, अध्ययनं शिक्षककेन्द्रितम् आसीत्। क्रमशः छात्रकेन्द्रितरूपेण आगतं। पुनः विषयकेन्द्रितरूपेण सब्जेक्ट् ओरियेण्टेड्, टीचर् ओरियेण्टेड्, स्टूडेण्ट् ओरियेण्टेड्, सब्जेक्ट् ओरियेण्टेड्, पुनः क्षेत्रकेन्द्रितमिति प्लेस् ओरियेण्टेड् एजुकेशन् इति। संस्कृतक्षेत्रे अपि टेक्नालजिकल् सेण्टर्ड् शिक्षणं तावत्पर्यन्तं परिणामः अत्र सञ्जातः, यन्त्रकेन्द्रितम् इति। परिवर्तनानुकूलम् आत्मनः संस्थापनमेव शिक्षाप्राप्तिः इति मम अभिप्रायः। आम् महोदय, शिक्षणक्रमे दीर्घकालिकानुभवो विद्यते भवदीयः, अतः शिक्षणक्रमे कानि कानि समाह्वानानि सम्मुखीक्रियन्ते शिक्षकैः इति? सम्प्रेषणम् अति मुख्यम् अङ्गं वहति। अत्र गुरुः, आचार्यः, पुनः छात्रः, मध्ये वक्ता, श्रोता इत्यपि वक्तुं शक्यते। यदि आचार्यः वक्ता अस्ति चेत् छात्राः श्रोता भवन्ति, यदि छात्राः वक्ता भवन्ति चेत् आचार्यः श्रोता भवन्ति। अतः परस्पर अत्र सम्प्रेषणं भवति। एतन्मध्ये आचार्यशिष्ययोः मध्ये कतिपयविधयः अत्र उपयुज्यते। किमर्थम् इत्युक्ते पुनः वैयक्तिकभेदे एव तत्र कारणं भवति। प्रबुद्धाः छात्राः भवन्ति, सामान्याः अपि भवन्ति। अत्र स्लो लर्नर्स्, मन्दमतयः, मन्दगत्या अधिगम्यमान छात्राः अपि भवन्ति। परन्तु अध्यापकस्तु समान एव, विषयवस्तु अपि समान एव, निर्दिष्टसमयमपि समानमेव। परन्तु सर्वेषाम् ऐक्यमत्येन सर्वेषां समानज्ञानप्राप्तिः, तेषाम् अन्तिमव्यवहारः समानतया भाव्यम् इति इदानीं कम्युनिकेटिव् अप्रोच् इति सुप्रसिद्धमस्ति। तद् पूर्वमेव अस्माकं मध्ये आसीत् संवादम् इति। आत्मनः विचाराणाम् अभिव्यक्तीकरणे एतद् निर्दिष्टस्थानमस्ति, उचितसमयमपि अस्ति। भवतां मनसि विद्यमानशङ्कायाः दूरीकरणं, मम मनसि विद्यमानविषयाणां तत्र अभिव्यक्तीकरणं, तद् साधुरेव सत्यस्य अन्वेषणे तद् भवति। छात्राणां मध्ये रुचिः ग्रन्थरूपेण अधिगमनापेक्षया यन्त्ररूपेण अधिगमे तेषां रुचिः। रुच्यनुगुणम् आत्मानं परिवर्तनमेव कौशलपूर्ण अध्यापकानां लक्षणं। तदनुगुणं यदि यन्त्रारोपितरूपेण भवति चेत् इतोपि उत्साहेन तस्य वर्धापनं कर्तुं शक्यते। छात्राणां मनसि तदा विषयज्ञानस्य प्रतिपादनम् अवश्यमेव भविष्यति इति मे विचारः। साम्प्रतिके काले संस्कृतसङ्गणकयोः उपादेयता कथं स्यादिति? मया पूर्वमेव उक्तं,
वैदिके काले यदासीत् तदेव अद्यापि विद्यते। समसामयिकसन्दर्भे अपि तदेव सत्यं भवति। ज्ञानस्य संरक्षणं, ज्ञानस्य प्रसारः, ज्ञानस्य विकासः, प्रिसर्वेशन् आफ् नालेड्ज्, ट्रान्स्फार्मेशन् आफ् नालेड्ज्, अड्वान्स्मेण्ट् आफ् नालेड्ज् इत्येव अस्माकम् अत्र वैदिककालात् वेदस्य संरक्षणं, प्रसारः, विचारः, विकासः इति अद्यापि तदेव भवति। कथम् इत्युक्ते देशकालादि अनुगुणं तस्य आत्मानं परिवर्तनं भवति। तदेव अस्माकं सङ्कल्पनं। पूर्वप्राथमिकशिक्षात् आरभ्य डीलिट् पर्यन्तं जनाः इदानीं यन्त्रस्य पुरतः एव। अभियान्त्रिकक्षेत्रे विद्यमानाः जनाः अत्र जावा इत्यादिकं प्रोग्रामर्स् इति कथ्यते। तद् क्षेत्रे निपुणाः विषयविशेषज्ञाः यदि संस्कृतम् अधिगच्छन्ति चेत् संस्कृतज्ञानां साकं शास्त्रज्ञानां साकं यदि यन्त्रे विद्यमान यदि प्रोग्रामिङ्ग् इत्यादिकं कुर्वन्ति चेत् विश्वगुरुः नातिदूरे विद्यते इति मम भाति। पुनः मनोवैज्ञानिकाः, पुनः अभियान्त्रिकाः, कंप्यूटर् विषयविशेषज्ञाः शास्त्रसंरक्षणे ते प्रवृत्ताः। अन्ते च प्रष्टुमिच्छामि यत् आत्मनिर्भर भारतम् इत्यभियानं सबलीकर्तुं संस्कृतशिक्षकस्य का भूमिका स्यादिति। अत्र आत्मनिर्भर भारते संस्कृताध्यापकानां विशिष्टं किं कर्तव्यम् इत्युक्ते प्रायः सर्वत्र प्रविधिमाध्यमेन प्रशिक्षणं प्रचारे विद्यते। संस्कृताध्यापकाः इतर अभियान्त्रिक विषयविशेषज्ञ सदृशाः इदानीं गूगुल् मीट् मध्ये, गूगुल् क्लास् रूम् मध्ये पाठयन्तः सन्ति। सर्वम् अत्र परिपालनं कुर्वन्ति। प्रशिक्षिताः, सिद्धाः प्रशिक्षिताश्च सन्ति इति अहं वदामि। अत्र जनबाहुल्यदेशमपि विद्यते। जनबाहुल्यदेशम् इत्युक्ते सामान्याः न, ज्ञानेन कर्मणा ज्ञानभूमिः, कर्मभूमिः, योगभूमिः, तपोभूमिः, पुनः त्यागभूमिः अस्ति। अतः वसुधैव कुटुम्बकभावना स्वतः एव अत्र विद्यते। तदेव आत्मबलम्, अस्माकं आत्मबलं तदेव भवति। पुनः तत्पराः सन्ति, भारतीयाः तत्पराः सन्ति। ततः तत्परतायाः कारणेन एव उत्पत्तिः भवति, उत्पत्तिद्वारा प्रगतिः भवति। इदानीं भवन्तः एव तत्र साक्षीभूताः। गत 10 मासेषु भारतस्य स्थानं किं भवति। मकरस्य प्रयोगः, मकरसङ्क्रमणकालात् अनन्तरम् अत्र सर्वेषाम् इञ्जेक्षन् प्राप्यते इति प्रतिदिनम् अत्र न्यूस् मध्ये अवलोकयामः। तत् आत्मनिर्भर भारतस्य एतद् अपेक्षया किं वक्तव्यमिति। पुनः सत्याहिंसा गुणैश्रेष्ठाः विश्वबन्धुत्वशिक्षकाः भारतीयाः कथमित्युक्ते विश्वबन्धुत्वशिक्षकाः इति सर्वदा अत्र टीवी मध्ये अत्र सर्वकारपक्षतः प्रसारं कुर्वन्तः सन्ति। साधु पेण्डेमिक् कोविड् पेण्डेमिक् काले अपि त्याज्यं न धैर्यं विदुरेऽपि काले इति। अत्र धैर्यस्य त्यागः न करणीयः, दृढतायाः अत्र प्रयोगः करणीयः इति सर्वकारपक्षतः सर्वदा प्रसारेण आत्मबलं तत्र संस्थापिताः। अत्र पुनः नास्ति उद्यमसमो बन्धुः। आत्मनिर्भर भारतस्य नास्ति उद्यमसमो बन्धुः। इदानीम् अवलोकयामः, कुत्रचित् कोविड् इञ्जेक्षन् कृते कुत्रचित् याचनार्थं न गम्यते। अस्माकं भारतदेशे आत्मनिर्भर भारतदेशे तत् निर्मापितं। तादृशपरिस्थितिः अत्र अनुभवामः। पुरतः एव अस्ति, अस्माकं पुरतः एव अस्ति। रक्षिताः भारतीयाः, रक्षिताः। तद् विषये अपि आत्मनिर्भरत्वमेव तत्र दृश्यते। अस्माकं भोजनमेव पक्वं भवति। मितबुक्, हितबुक्, रुचिबुक्, शुचिबुक् इत्यादि अस्माकम् अत्र पूर्वजानां तत्र जीवनं। मम अनुभूतिः भवति अत्र भारते उत्तमपरिवर्तनं स्वतः एव भविष्यति। छात्रेषु चिन्तनं परिवर्तनं कोविड् मध्ये यद्यपि नकाररूपेण नानुभवामः, कथञ्चित् अधिकतया अत्र किं कथ्यते अभिरुचिपूर्णाः अभिवृद्धि मध्ये परिवर्तनम् इत्यादिकं स्वतः आगतमिति मम विचारः। आचार्यवर्य, अस्माभिः सह संवादाय भवते कार्तज्ञं प्रकटयामि। नमो नमः। अवकाशं कल्पितवद्यः भूयो भूयः धन्यवादान् उक्त्वा विरम्यते मया। साधु विदुषां संसर्गः कस्य नौन्नतिकारकः सुष्ठु प्रतिपादितम् आचार्येण। मुकुल स्पर्धा विजेत्री नामोद्घोषो अपि अद्य प्रतिपाद्यः।
सत्यं पंख होते तो उड़ जाति रे इति गीतस्य मौलिकानुवादार्थम् एतत् क्रमिको विजेता अस्ति श्रीमान् श्रीकृष्ण मेहरः। कोटिशो वर्धापनानि भवते विजेत्रिवर। गीतमिदं संस्कृत स्वरेण समलंकरोति गायिका यशश्री जोशी। शतं दर्शयेयम्। स्मृतौलिनाहं गगनं ह्युपगता भूत्वा विहगे सम्प्रीतिभरिता। स्मृतौलिनाहं गगनं ह्युपगता भूत्वा विहगे सम्प्रीतिभरिता। दूरतो पश्यं रम्यर्तुरासि दूरतो पश्यं रम्यर्तुरासि रे आगन्तः नैव त्वमासि। प्रणयिन्नो जाल्मरे हृदस्त्वां क्षतं दर्शयेयम्। पक्षौ चेतोडिना गच्छेयम् प्रणयिन्नो जाल्मरे हृदस्त्वां क्षतं दर्शयेयम्। प्रिय प्रेक्षकाः, विजेतृ श्रृंखलायाः यथावत् प्रवर्तनाय अग्रिमम् अभिनवं गीतम् उपस्थाप्यते अत्र। न राजा रहेगा न रानी रहेगी, ये दुनिया है फानी और फानी रहेगी। न जब एक भी जिंदगानी रहेगी, तो माटी सभी की कहानी कहेगी, तो माटी सभी की कहानी कहेगी। दिखाएगी राणा के रण की निशानी, कहेगी शिवाजी के प्रण की कहानी, बताएगी मुगलों की बातें अजानी, उस गद्दार जयचंद की जिंदगानी। देशभक्ति परस्यास्य गीतस्य गेयतानुकूल मौलिकानुवादो भवद्भिः संस्कृत रसास्वादकैः अस्य मासस्य 25 दिनं यावत् अस्मभ्यं सम्प्रेषणीयः। निर्णयश्च तदनु 30 दिनाङ्के घोषयिष्यते। प्रिय प्रेक्षकाः, संस्कृतं गीतं स्वीयां प्रतिक्रियां च प्रेषयितुम् अस्मदीयाः अन्तर्जालीयाः सङ्केताः अवधारणीयाः। प्रिय प्रेक्षकाः, सद्यस्तनीया इयं यात्रा विरम्यते अधुना। आज्ञापयन्तु तावत् आगामि सप्ताहे पुनरागमनाय, किन्तु अवधेयं यावन्न शैथिल्यं तावत् समवधानता। नमो नमः। किरणो भूत्वा व्यातन् विवाहं यात्वा शामेघे तरङ्गायिताहं। किरणो भूत्वा व्यातन् विवाहं यात्वा